नमस्कारः। ईपीजी पाठशालायां पुनरेकवारं भवतां समेषां स्वागतम्। अहं श्यामदेवमिश्रः राष्ट्रीयसंस्कृतसंस्थाने मुक्तस्वाध्यायपीठे ज्योतिषशास्त्रे वरिष्ठसहायकाचार्योऽस्मि। सम्प्रति होराशास्त्रस्य षष्ठं पाठं पठामः। मित्राणि, गते पञ्चमे पाठे भवन्तः ग्रहाणां विविधविषयान् पठितवन्तः। तत्र ग्रहाणां रस वस्त्र द्रव्यादिषु कारकत्वं, पुनश्च कालरसयोः तेषां कारकत्वं, ग्रहाणां मित्रामित्रविचारः एवं ग्रहाणां विविधबलानि इति एते विषयाः भवद्भिः अधिगताः गते पाठे। सम्प्रति अस्मिन् षष्ठे पाठे मुख्यतया अरिष्टयोगाः अथ च अरिष्टभङ्गयोगाः इति भवन्तः पठिष्यन्ति। तर्हि आदौ पाठ्यांशं पश्यामः। तत्र आदौ प्रस्तावना, पुनः अरिष्टयोगविचारः, तस्मात् अरिष्टयोगानां परिभाषा, जातकस्य आयुर्निर्णयस्य द्विविधप्रकारः, सद्योरिष्टयोगाः, अरिष्टयोगाः, अरिष्टयोगानां प्रमुखतत्त्वानि, मातृमरणयोगाः, सगर्भमृत्युयोगाः, लग्नचन्द्रयोः निर्बलता, पापग्रहाणां दृष्टिः, पापग्रहैः उभयोः युतिः, राशीनां मृत्युभोगांशाः, गण्डान्ते जन्म, अरिष्टभङ्गाः इति एते विषयाः अध्येष्यन्ते भवद्भिः। भारतीयज्योतिषशास्त्रं त्रिस्कन्धात्मकमस्ति। होरास्कन्धान्तर्गतत्वेन जातकशास्त्रं मानवकल्याणाय जन्मतः मृत्युपर्यन्तं मार्गदर्शनं विदधाति। मानवजीवने घटितघटनानां शुभाशुभफलं तेनैव प्रकारेण ज्ञातुं प्रभवति यथा दर्पणे स्वकीयं प्रतिबिम्बम्। जन्मकालिकग्रहाणाम् आधारेण अस्मिन् शास्त्रे फलादेशः कृतोऽस्ति। होराग्रन्थेषु फलकथनस्य प्रकारद्वयं वर्तते। प्रथमं जन्मनक्षत्रविधिना, द्वितीयं जन्मलग्नादि12 आश्रितम्। होराशास्त्रस्य प्रमुखाचार्येषु आचार्यः वराहमिहिरः अग्रगण्यः अस्ति। अन्ये आचार्याः कल्याणवर्मा, वैद्यनाथ, मन्त्रेश्वर, भट्टोत्पल, ढुण्ढिराजप्रभृतयः सन्ति। तैः आचार्यैः अरिष्टयोगविषये बहवः विचाराः प्रतिपादिताः। जन्मजन्मान्तरेष्वर्जितानां कर्मणां फलम् अस्मिन् जन्मनि केन प्रकारेण मिलिष्यति, अस्य परिज्ञानस्य अन्यतमं साधनं ज्योतिषशास्त्रम् अस्ति। तद् अरिष्टविचारम् अत्र विस्तरेण पठामः। अरिष्टविचारः। वराहमिहिरः उवाच, आद्वादशाब्दान्तरयोनिजन्म नामायुष्कला निश्चयितुं न शक्यते, मात्रा च पित्रा कृतपापकर्मणा बालग्रहैर्नाशमुपैति बालकः। आद्ये चतुष्के जननीकृतवधर्ममध्ये तु पित्राजितपापसङ्घैः, बालस्तदन्त्यासु चतुःसमासु स्वकीयदोषैः समुपैति नाशम्। तत्र सप्तति आयुषि द्वादशाभ्यन्तरे बालानां कतिभिः कारणैः मरणसम्भवात् जन्मतः द्वादशाब्दं यावत् आयुषः अतिनिश्चितत्वम्। सर्वेषामेव जनिमतां सति अपि आयुर्योगे जन्मतः 12 वर्षाभ्यन्तरे तदायुर्न निर्णेतव्यम्। यतः तत्र प्रथमे 12शाब्दे मातृपितृकृतकिल्बिषैः बालग्रहैश्च बालकः मरणम् एति। तत्र प्रथमे वर्षचतुष्टये जननीकृतपापैः, ततः द्वितीयवर्षचतुष्के अर्थात् पञ्चमवर्षात् अष्टमवर्षं यावत् पितृकृतपापैः, अन्तिमे वर्षचतुष्के अर्थात् नवमवर्षादारभ्य 12वर्षपर्यन्तं स्वकीयदोषैः प्राक्तनैः बालारिष्टभूतैः बालकः मृत्युम् उपैति। अतएव 12शाब्दात् बालानाम् उक्तदोषपरिहारार्थं जपहोमादिकं करणीयम्। तथा उक्तमाचार्येण वेङ्कटेन। आद्वादशाब्दात् जन्तूनाम् आयुर्ज्ञातुं न शक्यते, जपहोमचिकित्साद्यैः बालरक्षान्तु कारयेत्।
पित्रोः दोषैः मृताः केचित् केचित् बालग्रहैः अपि अपरेरिष्टयोगाश्च त्रिविधाः बालमृत्यवः इति। अरिष्टयोगानां विचारः जन्मलग्नात् चन्द्रात् वा विधीयते। लग्नचन्द्रयोः निर्बलता अनयोरुपरि पापग्रहाणां दृष्टिः पापग्रहैः युतिः लग्नेश राशिशयोः निर्बलता तयोः त्रिक्स्थाने स्थितिः इत्यादि अनेनैव प्रकारेण अरिष्टयोगानां विचारः विधीयते। तर्हि आदौ अरिष्टयोगानां परिभाषा। अरिष्टशब्दः अनिष्टफलस्यैव वाचकोऽस्ति। ये जन्मसमये अरिष्टयोगाः ते मृत्युसूचकाः भवन्ति। संसारेऽस्मिन् उत्पन्नाः सर्वेऽपि जीवाः जीवितुम् इच्छन्ति। सर्वेष्वेव जीवेषु जिजीविषा भवत्येव। केऽपि जनाः रोगी दुःखी दरिद्री हीनाः वा भवेयुः अनेकासु आपत्सु वर्तमानेऽपि जीवितुम् इच्छन्ति। न कदापि मरणाय सन्नद्धाः भवन्ति। परं कालस्तु सर्वोपरि। किञ्च कालविधायकमिदं ज्योतिषशास्त्रम्। फलितज्योतिषशास्त्रे मृत्युसूचकानाम् अरिष्टयोगानां विवेचनं विस्तरेण प्रतिपादितमस्ति। यथा प्रश्नमार्गे आचार्येण उक्तम् आयुः पूर्वं परीक्षेत पश्चाल्लक्षणमादिशेत् अनायुषान्तु मर्त्यानां लक्षणैः किं प्रयोजनम्। अर्थात सर्वादौ आयुषः परीक्षणं करणीयं यत् तस्य जातकस्य आयुः कियन्मितं। यतो हि यदि तस्य आयुरेव नास्ति किन्तु तस्य जातके महापुरुषयोगाः विविधाः राजयोगाः सन्ति एवं ज्योतिषी तस्य विषये फलादेशं करोति चेत् तत् न समीचीनं। यतो हि अनायुषेभ्यः तस्य प्रयोजनमेव नास्ति। अतः उच्यते अनायुषां तु मर्त्यानां लक्षणैः किं प्रयोजनम्। मित्राणि आयुर्निर्णयः द्विप्रकारेण कर्तुं शक्यते योगेन दशया च। अतः योगैः ज्ञातायुः योगायुः तथा दशाभिः ज्ञातायुः दशायुः इति उच्यते। योगैः यद् आयुर्ज्ञानं क्रियते तत्र योगास्तु सप्तविधाः सन्ति। प्रथमं सद्योरिष्टयोगाः, द्वितीयं बालारिष्टयोगाः, तृतीयं विविधायोगरिष्टः, चतुर्थम् अल्पायुर्योगाः, पंचमं मध्यमायुर्योगाः, षष्ठं दीर्घायुर्योगाः एवं सप्तमम् अमितायुर्योगाः। तर्हि आदौ प्रथमं प्रकारम् अर्थात् सद्योरिष्टयोगान् पश्यामः। अयं सद्योरिष्टयोगोऽपि द्विविधः कालसूचकयोगः एवं अनुक्तकालसूचकयोगाः। तत्र ये योगाः अतिशीघ्रं सद्य एव शिशुं मृत्युं प्रयच्छन्ति ते सद्योरिष्टयोगाः इति नाम्ना व्यवह्रियन्ते उच्यन्ते। सद्योरिष्टयोगाः संवत्सरान्ते मृत्युदायकाः भवन्ति। नाम जननात् एकस्मिन् संवत्सरे एव जातकस्य मृत्युः भवति। यथोक्तं जातकपारिजाते विलग्नयातस्त्वपि देवमन्त्री विनाशिरिष्फालिगते शशाङ्के विलोकिते पापवियच्चरेण विभानुना मृत्युमुपैति बालकः इति। इत्यनेन इदम् अरिष्टदायुः ग्रहस्थितिः। जन्मकाले चन्द्रे षष्ठ अष्टम द्वादश भावानां गते सति तत्र सूर्यरहितेन अन्यपापग्रहेण वीक्षिते सति बृहस्पतिर्विलग्ने प्राप्तेपि जातकः मृत्युम् आप्नोति। अत्र विलग्नयातस्त्वपि देवमन्त्री इत्यनेन उक्तं भवति यत् लग्नवर्ती गुरुः अरिष्टनाशको भवति। यथा उक्तम् एक एव बली जीवः लग्नस्थोरिष्टसञ्चयं हन्ति पापक्षयं भक्त्या प्रणाम इव शूलिनः। शूलिने यदि प्रणामः क्रियते तर्हि पापक्षयम् असौ शूली हन्ति। तथैव एक एव बली जीवः लग्नस्थः यदि भवति चेत् अरिष्टसञ्चयम् अपि हन्ति सः। परन्तु यदि चन्द्रमा षष्ठाष्टमव्ययगतः पापदृष्टश्च भवति तदानीं लग्नवर्तिन्यपि गुरौ
तस्य बालकस्य रक्षा नैव भवति। अर्थात तादृशः गुरुः तं बालकं रक्षितुं नार्हति, अर्थात बालकस्य मृत्युः एव भवति। प्रबलारिष्टः अयमिति भावः। अत्र अस्यां कुण्डल्यां नीचस्थः चन्द्रः अष्टमस्थाने सूर्यरहितपापग्रहैः मङ्गलशनिराहुभिः दृष्टः वर्तते। अपि च अन्यं योगं पश्यन्तु। जीवांशकस्थिते मन्दे राहुणा च निरीक्षिते देहाधिपे शुभादृष्टे जातः सद्यो विनश्यति इति। अर्थात यत्र यत्र शनौ बृहस्पतेः नवांशे स्थितः भवति, अर्थात बृहस्पतेः नवांशे अर्थात शनिः यदि धनुषि स्यात् अथवा मीने स्यात् नवांशचक्रे, एवं राहुणा निरीक्षितो भवेत् तथा लग्नेशः शुभग्रहैः अवलोकितः न स्यात् तर्हि जातस्य सद्यः विनाशः भवति। अत्र अस्मिन् योगे लग्नेशः नीचस्थ चतुर्थस्थाने शुभग्रहैः दृष्टः न वर्तते। लग्नस्थः शनिः अंतिम नवांशे अर्थात मेषस्य अंतिम नवांशः धनु तस्मिन् धनुषि वर्तते। अयम् अंतिम नवांशस्तु यः धनुषः वर्तते तस्य स्वामी गुरुः, अतः जीवस्य नवांशः। सप्तमस्थानस्थितः राहुः तं शनिं पश्यति, अतः योगोऽयं सद्यः मृत्युदायको भवति। सम्प्रति अनुक्तकालसूचकयोगाः। यथा पूर्वोक्तं संवत्सराभ्यन्तरे बालकस्य मृत्युरेव सद्योरुष्टम् इति उक्तं, तत्र अनुक्तकालेपि वर्षमध्ये जातस्य मृत्युः यदा भवति तस्मिन् समये योगोऽयं घटते। यथा उक्तम् आचार्येण बृहज्जातके योगे स्थानं गतवति बलिनश्चन्द्रे स्वं वा तनुगृहमथवा पापैर्दृष्टे बलवति मरणं वर्षस्यान्तः किल मुनिगदितम् इति। यस्मिन्नरिष्टयोगे जातस्य मरणकालावधिः नोक्तः तस्मिन्नरिष्टयोगे योगकर्तारो ये ग्रहाः तेषां मध्याद्यः यः बलवान् सः यस्मिन् राशौ तस्मिन् जन्मकाले व्यवस्थितः सः राशिः बलिनः स्थानं तत्र तस्मिन् स्थाने चारवशात् चन्द्रे गते सति जातकस्य मरणं वक्तव्यम्। अथवा चन्द्रे स्वात्मीयस्थाने गते अर्थात जन्मनि चन्द्रः यस्मिन् राशौ वर्तते तस्मिन् राशे यदि गच्छेत् चारवशात् पुनः तस्यां स्थितौ तस्य जातकस्य मरणं वाच्यम्। तनुगृहम् अथवा लग्नोपरि चारवशात् चन्द्रग्रहस्य आगमनं यदा भवति तदा जातकस्य वर्षमध्ये मरणं वक्तव्यम्। त्रिष्वपि बलवद्ग्रहणम्। ननु चन्द्रः प्रतिमासं गोचरसञ्चारवशात् सर्वेष्वपि स्थानेषु गच्छति इति किं वर्षान्ते मरणम् उक्तमिति उच्यते। तेषु न केवलं गते चन्द्रे किन्तु बलयुक्ते चन्द्रे पापैः दृष्टे एव मरणं संभवति। अर्थात् यस्मिन् मासे बलवान् चन्द्रः पापदृष्टः भवति तस्मिन् मासे पूर्वोक्तस्थानेषु चारवशात् यदा चन्द्रः गच्छेत् तदा मरणं वक्तव्यम् इति मुनिभिः भाषितम्। सम्प्रति अरिष्टयोगानां वर्गीकरणम्। ज्योतिषशास्त्रान्तर्गतहोराशास्त्रस्य मानकग्रन्थेषु समुपलब्धानां सर्वेषाम् अरिष्टयोगानां वर्गीकरणम् अनेन प्रकारेण कर्तुं शक्यते। सामान्यतया अरिष्टयोगाः द्विविधाः भवन्ति। प्रियांसच्छात्राः, मया अरिष्टयोगस्य वर्गीकरणविषये उक्तं खलु। अरिष्टयोगाः द्विविधाः मुख्यतया भवन्ति। तत्र जातकारिष्टयोगाः पुनः पारिवारिकारिष्टयोगाः। योऽयं जातकारिष्टयोगः भवति सोऽपि पुनः द्विविधः। सद्योरिष्टयोगः पुनश्च बालारिष्टयोगः। तत्र केचन सद्योरिष्टयोगाः भवन्ति, केचन बालारिष्टयोगाः भवन्ति। तत्र सद्योरिष्टयोगाः अपि यथा पूर्वं भवद्भिः अधीताः कालसूचकत्वेन अनुक्तकालसूचकत्वेन द्विविधाः भवन्ति। नाम कालसूचकाः सद्योरिष्टयोगाः एवं अनुक्तकालसूचकाः सद्योरिष्टयोगाः। किन्तु इदमपि अत्र अवधेयं यत् एते ये कालसूचकाः योगाः भवन्ति
तत्र कालः एकवर्षात्मकः भवति, नाम जननात् एकवर्षाभ्यन्तरे एव सद्योवृष्टयोगः संघटते। तर्हि एकवर्षाभ्यन्तरे कालसूचकाः सद्योवृष्टयोगाः, पुनश्च अनुक्तकालसूचकाः अपि सद्योवृष्टयोगाः भवन्ति। तदतिरिच्य द्वितीयवर्षादारभ्य 12 वर्षाभ्यन्तरं यावत् ये योगाः घटन्ते ते भवन्ति बालारिष्टयोगाः। यस्तु द्वितीयः भेदः भवति कस्य, जातकारिष्टयोगस्य। पुनः यः मुख्यः पारिवारिकारिष्टयोगाः भवन्ति तत्र पितुः अरिष्टः भवति सूर्यम् आश्रित्य, पुनः मातुः अरिष्टस्य कारकः चन्द्रः, भ्रातुः अरिष्टकारकः मङ्गलः, मातुलस्य अरिष्टकारकः बुधः, मातामह्याः अरिष्टकारकः गुरुः, एवं बालस्य शनिः, मातृपित्रोः शुक्रः अपि कारकः भवति। तर्हि इत्थं भवता चक्रमपि दृष्टं, यथा आचार्यवैद्यनाथेन जातकपारिजाते उक्तं, तातां विकासोदरमातुलाश्च मातामही मातृपिता च बालः सूर्यादिकैः पञ्चमधर्मयातैः क्रूरर्क्षगैराशु हताः क्रमेण इति। लग्नात् पंचमः अथवा नवमः भावः पापर्क्षः यदा भवेत्, अर्थात् पंचम नवम स्थानयोः पापग्रहस्य राशिः यदा स्यात्, पापग्रह के सूर्य शनि भौमाः मुख्यतया, तर्हि एतेषां राशिः यदा भवेत् तत्र सूर्यादिग्रहैः प्राप्ते तातादीनाम् आशु शीघ्रमेव नाशः भवति। यथा सूर्ये तातस्य नाशः, चन्द्रे अंबिकायाः मातुः नाशः, भौमे सोदरस्य नाशः, बुधे मातुलस्य, गुरौ मातामह्याः पितामह्याः वा, शुक्रे मातृपित्रोः एवं शनैश्चर्ये जातकस्य मृत्युः भवति। अरिष्टयोगानां प्रमुखतत्त्वानि। सूर्यचन्द्रमसौ लग्नात् चतुर्थगतौ यदा भवेताम् एवं शनिः सप्तमस्थो भवेत् तदा अयं योगः मातुः मरणकारको भवति। एवं लग्नात् षष्ठगतः अशुभग्रहः सोदरस्य नाशको भवति। अत्र यदा यदा इति पुनरुक्तेन गोचरे वर्षे वा सोदरनाशकः इति ध्वन्यते। उक्तं यथा रसातलस्थो यदि भानुचन्द्रौ शनिस्मरस्थो मरणाय मातुः। रसातलस्थौ, रसातले स्थितौ, रसातलम् अर्थात् चतुर्थभावः पातालमिति। तर्हि पातालस्य नाम भूमेः अधः स्थितस्य प्रदेशस्य विचारः चतुर्थभावात् क्रियते, अतः रसातलमिति चतुर्थभावस्य संज्ञा। तर्हि रसातले यदि नाम चतुर्थभावे यदि भानुचन्द्रौ स्थितौ भवेताम् एवं शनिः स्मरस्थः भवेत्। स्मरस्थः, स्मरः कामदेवः, कामस्य विचारः कस्मात् भावात् क्रियते, कुण्डल्यां सप्तमभावात् कामस्य विचारः क्रियते, अतः सप्तमस्थः स्मरस्थः अर्थात् सप्तमस्थः। तर्हि सप्तमभावे यदि शनिः स्यात् तर्हि मातुः मरणाय अयं योगः भवति। पुनः यदा यदा क्रूरखगो विलग्नादरातिगः सोदरनाशहेतुः इति, अर्थात् विलग्नात् नाम लग्नात्, अरातिगः अर्थात् षष्ठभावगतः यदा क्रूरखगः भवति तर्हि सः सोदरस्य नाशाय हेतुः कारकः भवति। कथनस्य अयम् आशयः यत् लग्नात् अष्ठे यदि पापग्रहः भवेत् तर्हि सोदरस्य नाशः भवति। अन्येपि मातृमरणयोगाः। सम्प्रति सगर्भमृत्युयोगाः। पापद्वयमध्यसंस्थितौ लग्नेन्दु न च सौम्यवीक्षितौ युगपत् पृथगेव वा वदेन्नारी गर्भयुधा विपद्यते इति। पापद्वयमध्यसंस्थितौ लग्नेन्दु, लग्नेन्दु अर्थात् लग्नम् एवं चन्द्रमा, उभावपि यदि पापद्वयमध्यसंस्थितौ भवेताम् अर्थात् लग्नात् उभयोः स्थलयोः अर्थात द्वितीये एवं द्वादशे यदि पापग्रहाः भवेयुः, एवमेव चन्द्रः यत्र स्यात् तस्मात् द्वितीये भावे एवं द्वादशे भावे यदि पापग्रहाः भवेयुः, एवं उभावपि अस्यां स्थितौ सौम्यवीक्षितौ न भवेताम्, सौम्यग्रहैः शुभग्रहैः वीक्षितौ न स्याताम्,
तर्हि युगपदेव समकालिकमेव गर्भस्थ शिशोः एवं मातुः मरणं भवति इति भावः। लग्नेन्दु पापद्वय मध्य संस्थितौ द्वौ पापग्रहौ मध्यगतौ तदा अपि नारी गर्भसहिता म्रियते इति भावः। जन्मकाले लग्नं चन्द्रश्च पापद्वय मध्यगतौ अर्थात एकः पापग्रह द्वादशे स्थाने अपरः पापग्रह द्वितीये यदि स्यात् इति भावः। पुनः उक्तं न च सौम्य वीक्षितौ नाम शुभग्रहैः यदि अवलोकितौ दृष्टौ न स्यातामेतौ द्वावपि तर्हि स्त्री गर्भसहिता म्रियते। अथवा द्वादशे स्थाने एकः पापग्रहः अपरः द्वितीये तृतीये स्थाने चन्द्रश्च चतुर्थे पापग्रहः यदि भवति तदापि लग्नेन्दु पृथक् पृथक् रूपेण पापग्रहद्वयमध्यगतौ उच्यते इति भावः। अरिष्टयोगानां कानि कानि प्रमुखतत्त्वानि सन्ति इति बिन्दुशः पश्यामः एकवारं। जन्मलग्नचन्द्रलग्नयोः निर्बलता, उभयोः उपरि पापग्रहाणां दृष्टिः, अनयोः पापग्रहैः युतिः, लग्नेश राशिशयोः अस्तङ्गतत्वम्, उभयोः त्रिक्स्थाने स्थितिः, संध्याकाले दिग्दाहः, राशीनां मृत्युभागेषु जन्मकालिकचन्द्रस्थितिः, गण्डान्तराशिनक्षत्रेषु जन्म, पापग्रहैः दृष्टस्य चन्द्रस्य षष्ठे अथवा अष्टमे स्थितिः, पापग्रहैः दृष्टशुभानां षष्ठाष्टमे स्थितिः, केन्द्रत्रिकोणेषु अष्टमे वा पापग्रहाणां स्थितिः इति एते बिन्दवः सन्ति अरिष्टयोगोत्पत्तये। सम्प्रति जन्मलग्नचन्द्रयोः निर्बलता, सन्धिगल्लग्नं पंगुमूकबधिरादिसंज्ञायुक्तलग्नं पापाक्रान्तलग्नं च निर्बलं भवति। कालपरत्वे चन्द्रस्य शुभाशुभत्वम् उच्यते। शुक्लपक्षप्रतिपदारभ्य दशमीं यावत् चन्द्रः मध्यमवीर्यबली, पुनः द्वितीय दशके अर्थात शुक्लैकादशीमारभ्य कृष्णपञ्चमीं यावत् असौ चन्द्रः अतिशुभप्रदः अतिबलवान् बलवत्तमः वा भवति। तृतीय दशके अर्थात कृष्णपक्षपञ्चमीमारभ्य अमावास्यां यावत् चन्द्रः बलवर्जितः निर्बलः अशुभः भवति। अशुभोऽपि चन्द्रः शुभग्रहैर्युक्तः दृष्टश्चेत् तदा शुभदो भवति। उभयोरुपरि पापग्रहाणां दृष्टिः। द्वितीयं बिन्दुः। एकः पापग्रहः लग्ने स्थितः अन्यः अस्ते अर्थात सप्तमे यदि स्यात् द्वितीय पापग्रहः सप्तमगतः भवेत् एवं चन्द्रमा यत्र तत्रस्थः पापसंयुतः भवेत् अथवा पापदृष्टो भवेत् अथ च शुभग्रहैः असौ दृष्टः न स्यात् तदा मृत्युः अचिरात् अर्थात शीघ्रमेव संभवति। यथोक्तं बृहज्जातके पापाबुदयास्तगतौ क्रूरेण युतश्च शशी दृष्टश्च शुभैर्न यदा मृत्युश्च भवेदचिरात् इति। तृतीयं बिन्दुः। अनयोः अर्थात लग्नचन्द्रयोः पापग्रहैः युतिः। चन्द्रः पापग्रहेण संयुतः षष्ठ द्वादश अष्टम लग्नस्थानेषु स्थितः तथा शुभग्रहैः केन्द्रस्थानम् अतिरिच्य अन्यस्थानस्थैः न दृष्टः भवति तदा जातस्य मरणदायको भवति। उक्तं यथा क्रूरेण संयुतश्चसि स्मरान्त्यमृत्युलग्नगः कण्टकाद् बहिः शुभैः अवीक्षितश्च मृत्युदः इति। सम्प्रति चतुर्थं बिन्दुः। लग्नेश राशिशयोः अस्तङ्गते स्थितिः। लग्नेशः जातकस्य शरीरस्य अधिपतिः भवति। लग्नमेव जातस्य फलादेशस्य आधारः भवति। यथोक्तं ताजिकनीलकण्ठ्याम् आचार्यनीलकण्ठेन शरीरवर्णचिह्नायुर्वयोः मानं सुखासुखं जातिः शीलञ्च मतिमान् लग्नात् सर्वं विचिन्तयेत्। एतेषां समेषां विषयाणां विचारः कस्मात् लग्नात् भावात्। तर्हि मानवजीवनस्य शरीरं लग्नादेव विचारणीयं। तथा च चन्द्रात् जातकस्य मानसिकस्थितेः विचारः भवति। अतः तेन लग्नेश राशिशयोः अस्तता जातकस्य कृते अरिष्टसूचकः भवति। द्वावपि अस्तङ्गतौ स्यातां तर्हि जातकस्य अवश्यमेव अरिष्टदायकौ भवेताम्। पञ्चमः बिन्दुः वर्तते उभयोः त्रिक्स्थाने स्थितिः।
तत्र ग्रन्थकारः वदति क्षीणे हिमगौ व्ययगे पापैः उदयाष्टमगैः केन्द्रेषु शुभाश्च न चेत् क्षिप्रं निधनं प्रवदेत्। क्षीणश्चन्द्रः यदि लग्नात् द्वादशस्थैः तथा पापैः लग्नस्थैः अष्टमगतैश्च कंटकेषु चेद्यदि शुभाः न भवन्ति तदा जातस्य शीघ्रमेव मरणं ब्रूयात्। अपि च उवाच भगवान् गार्गिः क्षीणे चन्द्रे व्ययगते पापैः अष्टमलग्नगैः केन्द्रबाह्यगतैः सौम्यैः जातस्य निधनं वदेत्। अर्थात केन्द्रात् बहिस्थाः यदि सौम्यग्रहाः भवन्ति एवं पापग्रहाः अष्टमे लग्ने वा स्थिताः भवन्ति, अस्यां स्थितौ क्षीणे चन्द्रे व्ययगते सति क्षीणश्चन्द्रः यदि द्वादशे भावे भवेत् तर्हि जातस्य निधनं भवति इति भावः। सन्ध्याकाले दिग्दाहः सूर्यचन्द्रयोः उपरागः। यस्य जातकस्य जन्मनि सन्ध्याकालः भवति तत्काल लग्नगता होरा चन्द्रस्य भवति, अर्थात होरा लग्ने चन्द्रस्य होरा स्यात्। एवं यत्र तत्र राशेः अन्तिम नवांशगताः पापग्रहाः भवन्ति तदा एषः योगः जातस्य निधनाय भवति। उक्तं यथावराहेण सन्ध्यायां हिमदीधिति होरा पापैः भान्तर्गतैः निधनाय प्रत्येकं शशिपापसमेतैः केन्द्रैर्वास विनाशमुपैति। सन्ध्यायां संध्या काले यदि जन्म स्यात् एवं तस्मिन् समये हिमदीधितेः अर्थात चन्द्रस्य हिमवद्दीधितयः किरणाः भवन्ति यस्य सः हिमदीधितिः अर्थात चन्द्रः, तर्हि संध्यायां यदि चन्द्रस्य होरायां जन्म स्यात् एवं पापग्रहाः राश्यन्तगताः भवेयुः तथा शशिग्रहः पापैर्युक्तः केन्द्रस्थपापैर्युक्तः स्यात् तर्हि विनाशमुपैति जातकस्य मरणं करोति इति भावः। सप्तमं बिन्दुर्वर्तते राशीनां मृत्युभागे स्थितश्चन्द्रः। राशीनां मृत्युभागे स्थितश्चन्द्रः अपि अरिष्टदायको भवति। तत्र के मृत्युभागांशाः इति आचार्यवैद्यनाथेन जातकपारिजाते एवमुक्तं तनुश्चराहरारिखरः किरीटिनो घनः गुरुः हेयनखा नरानुकाः शशाङ्कभागा यदि तुम्बराधिके मुहूर्तजन्मादिषु मृत्युसूचकाः। अर्थात मुहूर्तेषु जन्मसु च मेषादिराशौ यदि तन्वादिकाः चन्द्रांशाः भवेयुः तदा ते मृत्युसूचकाः भवन्ति। यथा मेषे तनुः, अत्र तनुशब्देन मूर्तिः गृह्यते। मूर्तयः अष्टौ शिवस्य क्षिति जल पवन हुताशन यम आकाश सोम सूर्याख्याः इति। तर्हि अष्टमः अंशः चन्द्रः मेषस्य अशुभकरो भवति। यदि मेषस्य अष्टमे अंशे चन्द्रः स्यात् चेत् मृत्युभागांशे सः वर्तते इति भावः। वृषे शराः अर्थात पंचविंशः, अत्र कटपयवर्गभवैः इति सूत्रैः अङ्काः गृहीताः। तर्हि उक्तप्रकारेण अङ्कसङ्केतः ज्ञेयः। मिथुने रारिः, रारिः अर्थात द्वाविंशः। कर्के खराः, खरा अर्थात द्वाविंशः। पुनः सिंहे किरी अर्थात एकविंशः। कन्यायां टिनः अर्थात प्रथमः। तुलायां घनः अर्थात चतुर्थः। वृश्चिके गुरुः अर्थात त्रयोविंशः। धनुषि हेयः अर्थात अष्टादशः। मकरे नखः अर्थात विंशः। कुंभे नराः अर्थात विंशः। मीने नुकाः अर्थात दशमः। एते अंशाः एतेषु राशिषु क्रमशः मृत्युभागगाः इति उच्यन्ते। अस्मिन् अंशे यदि चन्द्रः स्थितो भवेत् तर्हि अरिष्टप्रदः इति भावः। गण्डान्त राशि नक्षत्रेषु जन्म इति अष्टमं बिन्दुः अरिष्टयोगस्य। गण्डान्तं ऋक्षसन्धिः स्यात्। ऋक्षसन्धिः कटकालिमीनभान्तं प्रगण्डान्तम् इति प्रसिद्धं। तेषां ताराः केषुचिन् नक्षत्रेषु केचित् भागाः गण्डान्तशब्देन उच्यन्ते। यथोक्तं मूलावासवयोर्मघाभुजगयोः पौष्णाश्वयोः सन्धिजं गण्डान्तं प्रहरप्रमाणमधिकानिष्टप्रदं प्राणिनाम् इति। ज्येष्ठा दानवतारसन्धिघटिका चाभुक्तसंज्ञा भवेत् तन्नाडिप्रभवाङ्गनासुत पशुप्रेष्याः कुलध्वंसकाः इति। अर्थात
मूलज्येष्ठयोः मघाश्लेषयोः रेवत्यश्विन्योः नक्षत्रयोः संधिगैः प्रहरप्रमाणं सार्धसप्तघटीप्रमाणं तत्र ज्येष्ठान्ते पादोनं घटिकाचतुष्टये मूलादौ घटिकाचतुष्टयं पादोनञ्च इति सम्मिश्रेण प्रहरप्रमाणं सार्धसप्तघटीप्रमितं गण्डान्तम् इति भवति। तद्गण्डान्तं प्राणिनाम् अधिकानिष्टप्रदं भवति अर्थात् अशुभं भवति। ज्येष्ठादानवतारयोः ज्येष्ठामूलनक्षत्रयोः संधिघटिका ज्येष्ठान्त्यमूलादिभवम् एकघटिकात्मकम् इति अभुक्तमूलसंज्ञा भवेत्। तस्याम् अभुक्तसंज्ञानाड्यां जायमानाः कन्याः पुत्राश्च चतुष्पदाः भृत्याश्च यस्मिन् कुले जायन्ते तत्कुलस्य नाशकाः भवन्ति। तत्र अभुक्ते जातस्य दोषशान्त्यै तस्य परित्यागः एव उत्कृष्टः पक्षः। अशक्तौ पितरि तस्य पुत्रस्य वा कन्यायाः 8 वर्षाणि यावत् पिता मुखं न पश्येत् इति भावः। अतः गण्डान्तराशिषु गण्डान्तनक्षत्रेषु जायमानः जातानाम् अरिष्टयोगः मृत्युर्योगः वा भवति। यथोक्तं गण्डान्ततारासहिते मृगाङ्के पापेक्षिते पापसमन्विते वा बालो लयं याति समृत्युभागे चन्द्रे तथा पापनिरीक्षिते च इति। सम्प्रति विषयसङ्ग्रहः। प्रेयांसच्छात्राः एतावता भवद्भिः अस्मिन् पाठे अरिष्टयोगानां विषये ज्ञानं लब्धम्। भवद्भिः ज्ञातं यत् अरिष्टयोगाः मुख्यतया द्विविधाः भवन्ति। तत्र जातकारिष्टयोगाः केचन भवन्ति, केचन च पारिवारिकारिष्टयोगाः भवन्ति। ये जातकारिष्टयोगाः भवन्ति नु तेपि मुख्यतया द्विविधाः। तत्र सद्योरिष्टयोगाः एवं बालारिष्टयोगाः। सद्योरिष्टयोगोऽपि पुनः कालसूचकत्वेन अनुक्तकालसूचकत्वेन द्विविधौ स्तः। तत्र कालसूचक अरिष्टयोगाः सद्योरिष्टयोगाः भवन्ति। तत्र तु जातकस्य जननात् 1 वर्षाभ्यन्तरे मृत्युः यदा भवति तदा एतेषां योगाः। पुनः अनुक्तकालसूचकयोगाः भवन्ति। तत्र अपि 1 वर्षाभ्यन्तरे कदाचिदपि मरणं भवति। वस्तुतः कालसूचकत्वे तु कालस्य निर्धारणं कर्तुं शक्यते, किन्तु अनुक्तकालसूचकत्वे कालस्य निर्धारणं प्रायः न कर्तुं शक्यते इति उभयोः अयमेव भेदः। पुनः बालारिष्टयोगाः यदा भवन्ति तदा बालारिष्टयोगास्तु 2य-वर्षादारभ्य 12-वर्षपर्यन्तं भवन्ति। तत्र आदिवर्षचतुष्टयं यावत् मातुः अरिष्टवशात् ततः पितुः अरिष्टवशात् तस्मात् पूर्वजन्मनि कृत अशुभकर्मवशात् बालारिष्टः भवति। पुनः पारिवारिकारिष्टयोगाः भवन्ति। पारिवारिकारिष्टयोगाः तत्र तु कारणीभूताः ग्रहाः सूर्यः पितुः कृते, चन्द्रः मातुः कृते, भ्रातुः कृते मङ्गलः, मातुलस्य कृते बुधः इति एवं क्रमेण अरिष्टयोगकारकाः ग्रहाः भवन्ति। यैः जातकस्य ये सम्बन्धिनः तेषां कृते अरिष्टः वाच्यः। अरिष्टकथनानन्तरम् अरिष्टभङ्गविषयेपि भवता ज्ञानं लब्धं यत् यदि लग्नेशः बली स्यात्, केन्द्रे स्यात्, शुभग्रहैः वीक्षितः स्यात्, अशुभग्रहैः वीक्षितः न स्यात् तर्हि अरिष्टभङ्गः भवति इति एवं मन्यते यत् अस्य पाठस्य अध्ययनेन अरिष्टयोगविषयाः सर्वेपि अंशाः सुस्पष्टाः अभूवन् इति शं धन्यवादाः।